श्रीमद्भागवते महापुराणे दशमस्कन्धे अथ पञ्चदशोऽध्यायः। श्रीशुक उवाच ततश्च पौकण्डवयश्रितौ व्रजे बभूवतुस्तौ पशुपालसम्मतौ गाश्चारयन्तौ सखिभिः समं पदैः वृन्दावनं पुण्यमतीव चक्रतुः। तन्माधवो वेणुमुदीरयन् वृतो गोपैर्गृणद्भिर्स्वयशो बलान्वितः पशून् पुरस्कृत्य पशव्यमाविशद विहर्तु कामः कुसुमाकरं वनम्। तन्मञ्जुगोशालिमृगद्विजाकुलं महन्मनः प्रख्यपयः सरस्वता वातेन जुष्टं शतपत्रगन्धिना निरीक्ष्य रन्तुं भगवान् मनोददे। स तत्र तत्रारुणपल्लवश्रिया फलप्रसूनोरुबरेण पादयोः स्पृशच्छिकान् वीक्ष्य वनस्पतीन् मुदा स्मयन्निवाहाग्रजमादिपूरुषः। श्रीभगवानुवाच अहो अमी देववरामरार्चितं पादाम्बुजं ते सुमनः फलार्हणं नमन्त्युपाधाय शिखाभिरात्मनः तमोपहत्यै तरुजन्म यत्कृतम्। एते लीनस्तव यशो किल लोकतीर्थं गायन्त आदिपुरुषानुपदं भजन्ते प्रायो अमी मुनिगणा भवदीय मुख्या गूढं वनेऽपि न जगत्यनकात्मदैवं नृत्यन्त्यमी शिखिन ईड्यमुदाहरिण्यः कुर्वन्ति गोप्य इव ते प्रियमीक्षणेन सूक्तैश्च गोकिलगणा गृहमागताय धन्यावणौकस इयान् हि सतां निसर्गः। धन्येयमद्य धरणी तृणवीरुदस्त्वत् पादस्पृशो द्रुमलता करजाविमृष्टाः नद्योद्रयः खगमृगा सदयावलोकैः गोप्योऽन्तरेण भुजयोरपि यत्स्पृहा श्रीः। श्रीशुक उवाच एवं वृन्दावनं श्रीमत्कृष्णः प्रीतमनाः पशून् रेमे सञ्चारयन् अद्रेः सरिद्रोदस्सु सानुगः क्वचिद् गायति गायत्सु मदान्दालिषु अनुव्रतैः उपगीयमानचरितः स्रग्वी सङ्कर्षणान्वितः क्वचिच्च कलहंसानाम् अनुकूजति कूजितम् अभिनृत्यति नृत्यन्तं बर्हिणं हासयन् क्वचित् मेघगम्भीरया वाचा नामभिर्दूरगान् पशून् क्वचित् आह्वयति प्रीत्या गोगापालमनोज्ञया चकोर क्रौञ्च चक्राह्व भारद्वाजांश्च बर्हिणः अणुरौति स्म सत्त्वानां भीतवद्व्याघ्रसिंहयोः क्वचित् क्रीडा परिश्रान्तं गोपोत्सङ्गोपबर्हणं स्वयं विश्रमयति आर्यं पादसंवाहनादिभिः नृत्यतो गायतः क्वापि वल्गतो युध्यतो मितः गृहीतहस्तौ गोपालान् हसन्तौ प्रशंसतुः क्वचित् पल्लवतल्पेषु नियुद्धश्रमकर्षितः वृक्षमूलाश्रयश्येते गोपोत्सङ्गोपबर्हणः पादसंवाहनं चक्रुः केचित् तस्य महात्मनः अपरे हतपाप्मानः व्यजनैः समविजयन् अन्ये तदनुरूपाणि मनोज्ञानि महात्मनः गायन्ति स्म महाराज स्नेहक्लिन्नदि शनैः एवं निगूढात्मगति स्वमायया गोपात्मजत्वं चरितैर्विडम्बयन् रेमे रमालालितपादपल्लवः ग्राम्यै समं ग्राम्यवत् ईशचेष्टितः श्रीदामा नाम गोपालः रामकेशवयोऽसखा सुबलस्तोककृष्णाद्या गोपाः प्रेम्नेदमब्रुवन् राम राम महाबाहो कृष्णदुश्च निबर्हन इतो विदूरे सुमहद्वनं तालालिसङ्कुलं फलानि तत्र भूरीणि पतन्ति पतितानि च सन्ति किं त्वरुद्धानि धेनुकेन दुरात्मना सोऽतिवीर्योऽसुरो राम हे कृष्ण कररूपदृक् आत्मतुल्यबलैरन्यैः ज्ञातिभिर्बहुभिर्वृतः तस्मात् कृतनराहारात् भीतैर्नृभिरमित्रहन् न सेव्यते पशुगणैः पक्षिसङ्गैः विवर्जितम् विद्यन्ते भुक्तपूर्वाणि फलानि सुरभीनि च एष वै सुरभिर्गन्धः विशूचिनोऽवगृह्यते प्रयच्छतानि नः कृष्ण गन्धलोभितचेतसां वाञ्छास्ति महती राम गम्यतां यदि रोचते एवं सुहृद्वच श्रुत्वा सुहृत्प्रियचिकीर्षया प्रहस्य जग्मतुर्गोपैः वृतौ तालवनं प्रभु बलः प्रविश्य बाहोभ्यां तालान् सम्परिकम्पयन् फलानि पातयामास मतङ्गजैवौजसा फलानां पततां शब्दं निशम्यासुररासभः अभ्यधावत् क्षितितलं सनगं परिकम्पयन्
समेत्य तरसा प्रत्यग्द्वाभ्यां पद्भ्यां बलं बलि निहत्योरसिका शब्दं मुञ्चन् पर्यसरत्कलः पुनरासाद्य संरब्ध उपक्रोष्ठापराक् स्थितः चरणौ अपरौ राजन् बलाय प्राक्षिपदृशा सतं गृहीत्वा प्रपदोः भ्रामयित्वा एकपाणिना चिक्षेपतृणराजाग्रे ब्राह्मणत्यक्तजीवितम् तेनाहतो महातालः वेपमानो बृहच्छिराः पार्श्वस्थं कम्पयन् भग्नः स चान्यं सोऽपि चापरम् बलस्य लीलयोत्सृष्ट करदेहहताहताः ताला च कम्पिरे सर्वे महावातेरिता इव नैतच्चित्रं भगवति ह्यनन्ते जगदीश्वरे ओतप्रोतमिदं यस्मिन् तन्तुष्वङ्गयता पटः ततः कृष्णं च रामं च ज्ञातयो धेनुकस्य ये क्रोष्ठाराभ्यद्रवन् सर्वे संरब्धा हतबान्धवाः तान्तानापततः कृष्ण रामश्च नृपलीलया गृहीतपश्चाच्चरणान् प्राहिणो तृणराजसु फलप्रकरसङ्कीर्णं दैत्यदेहै गतासुभिः रराजभूसतालाग्रैः गणैरिव नभस्थलम् तयोस्तत्सु महत्कर्म निशाम्य विबुधादयः मुमुचुः पुष्पवर्षाणि चक्रुर्वाद्यानि तुश्चुवुः आदतालफलानि आतन् मनुष्यागतसाध्वसाः तृणं च पशवश्चेरुः हतधेनुककानने कृष्णः कमलपत्राक्ष पुण्यश्रवणकीर्तनः स्तूयमानोऽनुगैर्गोपैः साग्रजो व्रजमाव्रजत् तं गोरजश्चुरितकुन्तलबद्धबर्ह वन्यप्रसूनरुचिरेक्षणचारुहासं वेणुं क्वणन्तमनुगैरनुगीतकीर्तिं गोप्यो दिदृक्षितदृशोऽभ्यगमन् समेताः पीत्वा मुकुन्दमुखसारगमक्षिभृङ्गैः तापं जहुर्विरहजं व्रजयोषितोऽह्नि तत्सत्कृतिं समधिगम्य विवेश गोष्ठं सव्रीडहासविनयं यदपाङ्गमोक्षम् तयोर्यशोदारोहिण्यौ पुत्रयोः पुत्रवत्सले यथा कामं यथा कालं व्यदत्तां परमाशिषः गदाद्वानश्रमौ तत्र मज्जनोन्मर्दनादिभिः नीवीं वसित्वा रुचिरां दिव्यस्रग्गन्धमण्डितौ जनन्युपहृतं प्राश्य स्वादु अन्नम् उपलालितौ संविश्य वरशय्यायां सुखं सुषुपतुर्व्रजे एवं स भगवान् कृष्णः वृन्दावनचरः क्वचित् ययौ रामं ऋते राजन् कालिन्दीं सखिभिर्वृतः अत गावश्च गोपाश्च निदागादपपीडिताः दुष्टं जलं पपुस्तस्याः तृषार्ता विषदूषितम् विशाम्बस्तदुपस्पृश्य दैवोपहतचेतसः निपेतुर्व्यसवः सर्वे सलिलान्ते कुरुद्वः वीक्ष्यतान् वै तथा भूतान् कृष्णो योगेश्वरेश्वरः ईक्षया अमृतवर्षिण्या स्वनातान् समजीवयत् ते सम्प्रतीतसंवृतयः समुत्थाय जलान्तिकात् आसन् सुविस्मिता सर्वे वीक्षमाणाः परस्परम् अन्वमं सततद्राजन् गोविन्दानुग्रहेक्षितं पीत्वा विषं परे तस्य पुनरुद्धानमात्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्ते धेनुकवधो नाम 15ोऽध्यायः।